वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालां प्रति स्वागतं व्याहरामि। मम नाम रेमिल्ल वेंकटरामकृष्णशास्त्री। अहं हैदराबाद विश्वविद्यालये आचार्यत्वेन कार्यं करोमि। अद्य पंचमपत्रे लघुशब्देन्दुशेखरे स्वादिसन्धौ ऋत्व उत्व यत्वादि विधीन् अधिकृत्य पाठयिष्यामि। अस्मिन् पाठे एते मुख्यांशाः सन्ति। ससजुषोरुः इत्यनेन सस्य ऋत्वं विहितम्। अतोरोरप्लुतादप्लुते हसिच इति सूत्रद्वयेन रोह उत्वं विहितम्। भो भगो घो अपूर्वस्य योषि इति सूत्रेण रोह यत्वं विहितम्। प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घः। नादिचि इत्यनेन तन्निषेधश्च विहितौ। अनन्तरं व्योर्लघुः प्रयत्नतरः शाकटायनस्य इत्यनेन लघुप्रयत्नतरः यकारः विहितः। इत्येते अंशाः अस्मिन् पाठे मुख्यतया बोध्यन्ते। तत्रादौ ससजुषोरुः इति ऋत्वविधायकं सूत्रं प्राचीनैः स्वौजसमौट् इत्यादि सूत्रे रवौजसमौट् इति न्यासकरणेन एकः पक्षः प्रतिपादितः। तदधिकृत्य आदौ किञ्चित् विचार्यते। ननु स्वौजसमौट् इत्यत्र प्रक्रियालाघवाय सोः स्थाने रोरेव पाठात् रवौजसमौट् इति न्यासो भवतु। एवमेव सुघटितेषु सुपिच इत्यादिषु सर्वत्र ऋग्रहणमेव अस्तु इति प्राचीनैः उक्तं खलु। इति चेत् तथा न सम्भवति, न युज्यते। कुत इति चेत् यशोत्र इत्यादौ रोह असिद्धत्वात् अतोरोरप्लुतादप्लुते इत्यनेन उत्वानापत्तिः दोषः स्यात्। तत्र यशस् अत्र इत्यवस्थायां सकारस्य ससजुषोरुः इत्यनेन ऋत्वे यशर् अत्र इति स्थिते अतोरोरप्लुतादप्लुते इत्यनेन उत्वे कर्तव्ये पूर्वत्रासिद्धम् इत्यनेन ऋत्वस्य असिद्धत्वात् उत्वमेव न सिद्ध्यति। अत्र यदि आरम्भसामर्थ्यात् असिद्धत्वं न भवति इति उच्यते तत्तु वक्तुं न शक्यते। कुत इति चेत् प्रथमैकवचने रामोऽत्र इत्यत्र रामशब्दात् रवौजसमौट् इति न्यासपक्षे ऋप्रत्यये तस्य सहजत्वात् असिद्धत्वाभावात् अतोरोरप्लुतादप्लुते इत्यनेन उत्वे गुणे पूर्वरूपे रामोऽत्र इति रूपं सिद्ध्यति। अतः प्रथमैकवचने चारितार्थ्यात् आरम्भसामर्थ्यात् ऋत्वम् असिद्धं न भवति इति वक्तुं न शक्यते। तत्र प्रथमैकवचने ऋत्वस्य सहजत्वात् असिद्धत्वं न भवति। अतः
यशोत्र इत्यत्र उत्वसित्यर्थं रौजसमौट् इति न्यासो न कर्तव्यः। स्वौजसमौट् इति यथा न्यासमेव साधु युक्तम्। इदानीं ससजुषोरुः इति सूत्रस्य अर्थः विव्रियते। ससजुषोः रुः इति पदच्छेदः पदस्य इत्यनुवृत्तं ससजूर्भ्यां विशिष्यते, तेन तदन्तविधिः। एवञ्च सान्तस्य सजुशब्दान्तस्य च पदस्य रुः स्यात् इत्यर्थः। अलोन्त्यस्य इति परिभाषया अन्त्यस्य आदेशः भवति। सजूरित्यत्र व्यपदेशिवद्भावेन तदन्तत्वात् ऋत्वसिद्धिः। व्यपदेशिवद्भावो अप्रातिपदिकेन इति वा ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति वा अत्र न प्रवर्तते। तत्परिभाषाद्वयं प्रत्ययविधिविषयमिति असमासे निष्कादिभ्यः इति सूत्रे भाष्ये स्पष्टत्वात्। अतः तत्र प्रातिपदिकविषयेपि सजुष् इति प्रातिपदिकविषयेपि व्यपदेशिवद्भावं स्वीकृत्य तदन्तत्वात् ऋत्वं क्रियते। पदान्तसकारे जस्त्व अप्राप्य ऋत्वविधानस्य वैयर्थ्यापच येरणाप्राप्तिन्यायेन ऋत्वं जस्त्वस्य अपवादो भवति। श्रेयान् इत्यादौ तु अस्य असिद्धत्वात् संयोगान्तलोप एव इति दिक्। अनन्तरं सूत्रम् अतोरोरप्लुतादप्लुते इति। इदम् उत्वविधायकं सूत्रम्। अतः रोः अप्लुतात् अप्लुते इति पदच्छेदः। ऋत उत् इत्यतः उत् इत्यनुवर्तते। येङः पदान्तादति इत्यतः अति इत्यनुवर्तते। अतः इति पंचम्यन्तम्। एवञ्च अप्लुतादतः परस्य रोः उत् स्यात् अप्लुते अति इति सूत्रार्थः। शिवोर्च्यः इति उदाहरणं। शिवस् अर्च्यः इति स्थिते भो भगो अघो अपूर्वस्य योषि इति सूत्रेण प्राप्तस्य यत्वस्य अयम् अपवादः। अतः अनेन सूत्रेण शिवस् अर्च्यः इत्यत्र सकारस्य ऋत्वानन्तरं तत्र रोः उत्वे शिव उ अर्च्यः इति जाते आद्गुणः इति गुणे शिवो अर्च्यः इति जाते एङः पदान्तादति इत्यनेन पूर्वरूपे शिवोर्च्यः इति रूपं सिद्ध्यति। अतः शिवोर्च्यः इत्यादौ प्राप्तस्य यत्वस्य इदम् अपवादसूत्रम्। ननु त्रैपादिकयत्वस्य उत्वदृष्ट्या असिद्धत्वात् येरणाप्राप्तिन्याय विषयतया तस्य अपवादत्वं कथम् इति चेत् उच्यते शृणु। यदि उत्वन्नोच्यते तर्हि यत्वं प्राप्नोति इति तावन्मात्रेणैव अपवादत्वम् इति भावः। यदि अतोरोरप्लुतादप्लुते इत्यनेन उत्वन्न विधीयते तदानीं शिवसर्च्यः इत्यत्र सकारस्य ऋत्वे
भूभुवो इत्यादिना यत्वं भवति। अतः उत्व विधान अभावे यत्वं प्राप्नोति इति कृत्वा उत्वं विधीयते। अतः उत्वं यत्वस्य अपवादः भवति इत्युच्यते। सस्य ऋत्वे कृते यत्वस्य उत्वगुणयोः कृतयोः यत्व अप्राप्तिरेव इति एतावतैव उत्वस्य यत्व अपवादत्वम् इति भावः। अस्मिन् सूत्रे विद्यमानानां पदानां सार्धक्यं प्रतिपाद्यते। अतः इति तपकरणात् देवा अत्र इत्यत्र उत्वन्न भवति। अत्र देवशब्दात् प्रथमा बहुवचने जस्प्रत्यये देवास् अत्र इत्यवस्थायां सकारस्य ससर्षोरुः इत्यनेन ऋत्वे अत्र आकारात् परस्य ऋत्वस्य उत्व अप्राप्त्यर्थम् अतः इति तप्रकरणं कृतं। कृते तु तप्रकरणे दीर्घात् परस्य ऋत्वस्य उत्व अप्राप्तेः देवा अत्र इति रूपं सिद्ध्यति। अन्यथा अकारात् परस्य ऋत्वस्य उत्वं स्यात्। एवम् अति इत्यत्रापि तप्रकरणं कृतम्। एतत् तप्रकरणात् श्व आगन्ता इत्यत्र उत्वन्न भवति। तत्रापि दीर्घे आकारे परे ऋत्वस्य उत्वं यथा न स्यात् तदर्थम् अति इति तप्रकरणं कृतम्। अप्लुते इत्युक्तेः तिष्ठत पय अप्लुते इत्युक्तेः तिष्ठतु पय आग्निदत्ता इत्यत्र उत्वन्न। अत्र आग्निदत्ता इत्यत्र अकारस्य गुरोरनुतः इत्यादि सूत्रेण प्लुतः आगच्छति। तादृश प्लुतपरकत्वेन अत्र पयस् शब्दसम्बन्धिनः ऋत्वस्य उत्वन्न भवति। अप्लुतात् इत्युक्तेः ये हि शुश्रूताः अत्र स्नाहि इत्यत्र उत्वन्न। अत्र प्लुतस्य असिद्धत्वात् उत्वे कर्तव्ये प्लुतस्य असिद्धत्वात् अतः परत्वात् उत्वप्राप्तिः। अप्लुतात् इति विशेषणे तु तत्सामर्थ्यात् असिद्धत्वं न भवति। तपरकरणस्यैव तादृशसामर्थ्यं वर्तते इति तु वक्तुं न शक्यते। कुत इति चेत् दीर्घनिवृत्त्या तपरकरणस्य चारितार्ध्यात्। अतः अप्लुतात् इत्युक्तेः ये हि शुश्रोताः अत्र स्नाहि इत्यत्र उत्वन्न भवति। अप्लुतात् इति प्रतियोगित्वेन अप्लुतस्य आश्रयणे कश्चन विशेषः वर्तते, तदुच्यते। शुश्रोतः इति कस्यचित् संज्ञा संबुद्धौ दूराद्धूते च इत्यनेन प्लुतः। अत्र प्लुतस्य असिद्धत्वात् अतः परत्वात् उत्वप्राप्तिः। अप्लुतादिति विशेषणे तु प्रतियोगित्वेन तदाश्रयेण सामर्थ्यात् प्लुतस्य न असिद्धत्वम्। आश्रयासिद्धः इति भाष्योक्तेः तपरकरणस्य तु न तत्सामर्थ्यं दीर्घनिवृत्त्या चरितार्थत्वात्। अप्लुतादित्यत्र अन्यत्वस्यापि नैर्धत्वेन तत्र न प्लुतः अप्लुतः अप्लुतात् इत्युच्यते।
नयः अन्यत्वमपि एकः अर्थः वर्तते। अतः अन्यत्वस्यापि नयर्धत्वेन अप्लुत इत्यस्य प्लुतभिन्नत्वम् अर्थः। तथा च भेदप्रतियोगी प्लुतः। एवञ्च भेदप्रतियोगित्वेन तदाश्रयेण सामर्थ्यात् पूर्वत्रासिद्धम् इति असिद्धत्वं बाध्यते इति तदाशयः। अत्र पूर्वत्रासिद्धम् इत्यसिद्धत्वमेव बाध्यते, न तु बहिरङ्गासिद्धत्वम्। अत एव आगच्छ हे पयोट्, आगच्छ हे पयोद इत्यादौ प्लुतसिद्धिः तदुपपाद्यते। पयसि अटति इत्यर्थे पयशब्दपूर्वात् अटतेः पयोट् इति रूपम्। पयः ददाति इत्यर्थे पयशब्दपूर्वात् ददातेः आतोनुपसर्गे कः इति कप्रत्यये पयोद इति रूपम्। उभयत्रापि समस्तपदस्थ वर्णद्वयस्य सापेक्षत्वेन उत्वस्य अंतरंगत्वम्। वाक्यस्य टेः प्लुत उदात्तः इत्यधिकारोक्ते दूराद्धूते च इति प्लुतस्य वाक्यत्व संपादक पदांतर सापेक्षत्वेन बहिरंगत्वम्। एवं अंतरंगत्व दृष्ट्या बहिरंगस्य प्लुतस्य असिद्धत्वेन प्रथमतः उत्वे प्लुतसिद्धिः। अन्यथा प्रतियोगित्वेन आद्ये अट्शब्द अकारस्य दूराद्धूते च इत्यनेन अन्त्ये पयोद इत्यत्र यकार अकारस्य गुरोरनृत इति प्लुते तस्य उत्वदृष्ट्या सिद्धत्वात् आद्ये पयोट् इत्यत्र अप्लुतपरत्वाभावात् अन्त्ये पयोद इत्यत्र अप्लुतात् परत्वाभावात् उत्पन्न स्यात्। अतः तत्सामर्थ्यात् पूर्वत्रासिद्धम् इत्यसिद्धत्वमेव बाध्यते, न तु बहिरंगासिद्धत्वम् इति भावः। अत्र अंतरंगपरिभाषा प्रवर्तते वा न वा इत्यत्र विचारः क्रियते। ननु अंतरंगपरिभाषायाः वाहवूट् सूत्रज्ञापितत्वेन सापादिकत्वात् तदृष्ट्या त्रिपाद्याः असिद्धत्वात् तत्र अंतरंगपरिभाषायाः अप्रवृत्त्या कथमनया प्लुतस्य असिद्धत्वप्रतिपादनम् इति चेत् अंतरंगपरिभाषा दृष्ट्या पूर्वत्रासिद्धम् इत्यनेन बहिरंगस्य प्लुतस्य असिद्धत्वेपि न क्षतिः। परिभाषा दृष्ट्या असिद्धस्यापि बहिरंगस्य परं प्रति नाम अंतरंगं प्रति असिद्धत्वं संभवत्येव। कथमिति चेत् स्वदृष्ट्या अविद्यमानस्य परं प्रति अविद्यमानत्व प्रतिपादनं दृश्यते लोके, तथैव अत्रापि प्रकृते परिभाषा दृष्ट्या अविद्यमानस्यापि त्रैपादिकस्य बहिरंगस्य अंतरंगं प्रति असिद्धत्व प्रतिपादनं युज्यते एव। अंतरंगस्य असिद्धत्वे तु प्रतिपाद्याभावे इव कं प्रति असिद्धत्वं प्रतिपाद्येत। तत्र परिभाषा दृष्ट्या यदसिद्धं तत् अंतरंगदृष्ट्यापि असिद्धत्वं वक्तुं शक्यते।
स्वदृष्ट्या यत् अविद्यमानं तत् परं प्रति अविद्यमानमिति प्रतिपादयितुं शक्यते एव खलु लोके। तद्वत् अत्रापि परिभाषा दृष्ट्या अविद्यमानस्य त्रैपादिकस्य बहिरंगस्य अंतरंगदृष्ट्या अपि असिद्धत्वप्रतिपादनं युज्यते इत्युक्तम्। अतः अत्र अंतरंगपरिभाषाप्रवृत्तिप्रतिपादनं युज्यते एव इति तात्पर्यम्। तत्र आद्ये वाक्यस्य टेः प्लुतः अन्त्ये रेफदकारसंयोगपरत्वेन अकारस्य गुरुत्वात् गुरोः इति प्लुतः। तत्र पयोट् इत्यत्र वाक्यस्य टेः प्लुतो उदात्तः इत्यनेन प्लुतः भवति। अन्त्ये पयोद इत्यत्र रेफदकारसंयोगपरत्वेन अकारस्य गुरुत्वात् गुरोः इति प्लुतः भवति। अप्लुत इति प्रतियोगित्वेन प्लुतस्य आश्रयण सामर्थ्यात् एरणाप्राप्तिन्यायेन प्रत्यक्षत्वेन च पूर्वत्रासिद्धत्वमेव बाध्यते न तु बहिरंगासिद्धत्वम्। सुश्रोताः इत्यादौ तु एकवाक्यतामात्र सापेक्षत्वात् प्लुतो अंतरंगः भिन्नवाक्यस्य अकारसापेक्षत्वात् उत्वं बहिरंगम् इति स्पष्टं भाष्ये। रोः इत्यत्र उकार इत्संज्ञकरेफस्य इत्यर्थः। तत्र ससजुषो रुः इत्यनेन विहितः रुः तत्र उकारः इत्संज्ञकः। अतः उत्वमपि रोः विधीयते। नाम अनुबंध उकारानुबंध सहितस्य रेफस्य उत्वम् इत्यर्थः। अतः केवल रेफस्य उत्वम् अनेन न भवति। तेन प्रातरत्र भ्रातर्गच्छ इत्यादौ उत्वन्न। अत्र प्रातरित् अव्ययम् तत्र विद्यमानः रेफः केवल रेफ एव न तु उकारानुबंधकः रुः। अतः उत्वं रोह एव उत्वं विहितम्। अतः प्रातरत्र इत्यत्र रेफस्य उत्वं न भवति। एवमेव भ्रातर्गच्छ इत्यत्र भ्रातृशब्दात् संबोधन प्रथमैकवचने भ्रातर् इति भवति। अत्रापि रेफः भ्रातर् ऋकारस्थाने यः अकारः आगतः तस्य रपरत्वेन भ्रातर् इति शब्दः निष्पन्नः। तत्रापि रेफः उकारानुबंधकः न। अतः तत्रापि उत्वं न भवति। एवं रोः इति उकारेत्संज्ञकरेफस्य ग्रहणात् प्रातरत्र भ्रातर्गच्छ इत्यादौ उत्वं न। एवं देव रुहि इत्यादौ च न दोषः। रुहि इत्यत्र रु इति धातुः तत्र विद्यमानः उकारः न अनुबन्धः। अतः उकारानुबन्धक रेफस्यैव उत्वविधानात् रुहि इत्यत्र धातुगत रु इत्यस्य उत्वं न भवति इति न दोषः। अनन्तरं सूत्रं यत्त्वविधायकं भो भगो अघो अपूर्वस्य योषि। भो भगो अघो अपूर्वस्य यः अशि इति पदच्छेदः रोसुपि इत्यतः रोह इत्यनुवर्तते। भोश्च भगोश्च अघोश्च अश्च इत्येतेषां द्वन्द्वः। एते पूर्वे यस्मात् सः तस्य भो भगो अघो अपूर्वस्य
इति बहुव्रीहिसमासः। पूर्वशब्दः प्रत्येकं सम्बध्यते। भूपूर्वस्य, भगोपूर्वस्य, अघोपूर्वस्य, अपूर्वस्य इत्येवं रीत्या अर्थः स्वीकार्यः। एवञ्च एतत्पूर्वस्य नाम भो भगो अघो अपूर्वस्य रोः यादेशः स्यात् अशिपरे इति सूत्रार्थः। रोस्सुपि इत्यतः रोः इत्यनुवर्तते, न तु रो री इत्यतः। कुत इति चेत् अत्र यत्वं रोः एव यत्वं विधीयते, न तु रेफमात्रस्य। यतः पूर्वमुक्तं रोः इत्यत्र उकारानुबन्धकस्य रेफस्य ग्रहणं, रोरी इत्यत्र रः इति केवलरेफमात्रस्य निर्देशः। अतः उकारानुबन्धकस्य रेफस्यैव उत्वम् इति स्वीकरणीयम्। तेन प्रातरत्र इत्यादौ अतिप्रसङ्गः न। अन्यथा प्रातरत्र इत्यत्र रेफस्य विद्यमानत्वात् अनेन सूत्रेण यत्वं प्रसज्येत। अतः रोस्सुपि इत्यतः एव रोः इत्यनुवर्तते इत्युक्तम्। भो भगो इत्यादि ओकारान्तानामेव अनुकरणम्। सौत्रत्वात् भगो अघो शब्द औकारयोः अकाराभ्यां प्राप्तं पूर्वरूपात्मकं संधिकार्यं न। इदं प्राचाम् अनुरोधेन। वस्तुतस्तु सूत्रे रान्तानामेव अनुकरणम्, अतः असन्धिः न्याय एव इति बोध्यम्। सूत्रे अशिग्रहणं कृतं, तस्य प्रयोजनमुच्यते, ननु अत्र अशिग्रहणं व्यर्थम्। न च देवाः सन्ति इत्यत्र रेफस्य यत्वव्यावृत्यर्थं तदिति वाच्यम्। अत्र अशिग्रहणाभावे देवाः सन्ति इत्यत्र सकारस्य रेफे सशिशोरुः इत्यनेन ऋत्वे ऋत्वस्य यत्वव्यावृत्यर्थम् अशिग्रहणम् आवश्यकम् इति वक्तुं न शक्यते। कुत इति चेत् यत्वस्य असिद्धतया विसर्गे तस्य सत्वे देवाः सन्ति इति सिद्धेः इत्युक्तम्। इति चेत् न विसर्गस्य स्थानिवद्भावेन ऋत्वात् यत्वापत्तेः। तत्र पूर्वपक्षमते देवास् सन्ति इत्यवस्थायां सकारस्य ससशिशोरुः इत्यनेन ऋत्वे तस्य अशिग्रहणाभावपक्षे भो भगो इत्यादिना यत्वं प्रवर्तते इति न आशङ्कनीयम्। कुत इति चेत् यत्वस्य असिद्धतया रेफस्य विसर्गे तस्य सत्वे देवाः सन्ति इति रूपं सिद्ध्यत्येव, अतः अशिग्रहणम् अनावश्यकम् इति तस्य अभिप्रायः। किन्तु अत्र ऋत्वस्य विसर्गे विसर्गस्य स्थानिवद्भावेन ऋत्वात् यत्वापत्तिः दोषः इति सिद्धान्तेन उच्यते। यदि यत्वप्राप्तिः उच्यते तदानीं तस्य अल्विधित्वात् अनल्वधौ इति स्थानिवद्भावनिषेधः वर्तते इति चेत् तदपि वक्तुं न शक्यते। तदेव उच्यते न च अनल्विधाविति स्थानिवद्भावनिषेधः इति रोः इति समुदायरूपाश्रयणेन अल्विधित्वाभावात्। यथा अग्रहीत् इत्यत्र
ग्रहोलिटी इति दीर्घस्य स्थानिवद्भावेन इट्त्वात् इटईटी इति प्रवर्तते तथा इहापि विसर्गस्य स्थानिवद्भावेन ऋत्वात् यत्वं प्रवर्तेत। तथा च स्थानिवत्सूत्रे एवं वर्तते भाष्ये विशिष्टं ह्येषो अनलमाश्रयते इटन्नामा इति। एतच्च अल्मात्रवृत्तिः तद्घटितो वा यो धर्मः तदाश्रये विधौ न स्थानिवतु इति वदतां प्राचां मतानुरोधेन। वस्तुतस्तु अल्त्वव्याप्य धर्मावच्छिन्न स्थानितानुरूपित आदेशताश्रये अतिदिदीक्षितः यो धर्मः तदाश्रये विधौ न स्थानिवतु इति अनल्विधौ इत्यस्य अर्थः। प्राचां मते रु इति समुदायरूपाश्रयणात् तस्य अल्विधित्वाभावात् अनल्विधौ इति स्थानिवद्भावनिषेधः न प्रवर्तते इत्युक्तम्। वस्तुतस्तु सिद्धान्तमते अल्त्वव्याप्य धर्मावच्छिन्न स्थानितानिरूपित आदेशताश्रये अतिदिदीक्षितो यो धर्मः तदाश्रये विधौ न स्थानिवतु इति अनल्विधौ इत्यस्य अर्थः। अतएव भाष्ये रेफस्य विसर्गस्थानित्वेन तद्वृत्तिरुत्वाश्रयम् अपि इदम् अल्विधिरेव स्थान्यल्वृत्तिधर्माश्रयत्वात् इत्युक्तम्। अतः ऋत्वमपि अल्विधिः इति कृत्वा अनल्विधौ इति स्थानिवद्भावनिषेधः भवति इति सिद्धान्तपक्षे भवति। आग्रहीदित्यत्र तु दीर्घे लोपे इट्त्वेनैव निवेशः इति विशेषः। तत्र इट् इति समुदायरूपेणैव दीर्घविधायकसूत्रे लोपविधायकसूत्रेपि उक्तत्वात् तस्य अल्विधित्वं न भवति। अतः अनल्विधौ इति स्थानिवद्भावनिषेधः तत्र न भवति। अत्र तु स्थानिवृत्तिधर्मः ऋत्वरूपः। अतः स्थानिवृत्ति ऋत्वाश्रय धर्मः अत्र स्वीक्रियते इति कृत्वा अस्य अल्विधित्वं वर्तते। अनल्विधौ इति स्थानिवद्भावनिषेधः भवति इति सिद्धान्तपक्षे अभिप्रायः। एवञ्च ऋत्वाश्रयविधौ यत्वे कर्तव्ये अनल्विधाविति निषेधप्रवृत्त्या देवाः सन्ति इति अश्ग्रहणस्य प्रयोजनं न भवति। तर्हि अश्ग्रहणस्य प्रयोजनं किम् इति चेत् पयस्सु इत्युक्तम्। अश्ग्रहणाभावे पयस्सु इत्यादौ दोषः स्यात्। तत्र रोसुपि इति रोरेव विसर्गस्थानित्वं नियमशास्त्राणि च वाच्यवृत्त्या विधायकान्येव भवन्ति। आर्थिकार्थमादाय तु निषेधकानि। तत्र वाच्यवृत्त्या नियमशास्त्राणि विधायकान्येव, परन्तु तात्पर्यार्थस्वीकारेण निषेधकान्येव भवन्ति। तथा च रोसुपि इत्यस्य रुभिन्नस्य विसर्गो न भवति इत्यर्थलाभेन रोः विसर्गस्थानित्वाभावेन रेफस्यैव तल्लाभेन पयस्सु इत्यादौ अनल्विधाविति निषेधशङ्कायाः अवकाशो नास्ति। तत्रापि रोह रेफस्य विसर्ग इत्यर्थे तु अश्ग्रहणं व्यर्थम् इत्युक्तम्। तत्र रोसुपि इत्यत्र रोः विसर्गस्थानित्वाभावेन रेफस्यैव विसर्गस्थानित्वेन पयस्सु इत्यादौ अनल्विधौ इति स्थानिवद्भावनिषेधः न प्रवर्तते। अतः विसर्गस्य स्थानिवद्भावेन
ऋत्वे सिद्धे तस्य यत्वापत्तिः दोषः भवति। अतः पयस्सु इति अश्ग्रहणस्य प्रयोजनं भवितुमर्हति। यदि रोस्सुपि इत्यत्रापि रोः रेफस्य विसर्गः इत्यर्थः स्वीक्रियते, तत्रापि अनल्विधौ इति स्थानिवद्भावनिषेधप्रवृत्तेः पयस्सु इत्यपि प्रयोजनं न भवति, तदानीम् अश्ग्रहणं व्यर्थमेव भवति इत्युक्तं। नन्वेवं प्रकृतसूत्रभाष्यप्रामाण्यात् सूत्रोपात्तस्य स्थानिनः अल्रूपत्वेपि अनल्विधाविति निषेधप्रवृत्तौ हे राम इत्यादौ सम्बुद्ध्यवयवस्य हलः सस्य लोपे तद्वृत्ति सुप्त्वस्य अल्धर्मत्वेन स्थानिवद्भावे पदत्वासिद्धिः इति। तथा च हे राम पाहि माम् इत्यादौ तिङतिङः इति निघातो न स्यात् इति चेत् न आनुमानिकस्थान्यादेशभावस्वीकारेण रामेत्यस्य स्थानिवद्भावेन सुबन्तत्वस्य तत्प्रयुक्तकार्यस्य वा लाभेन पदत्वसिद्धेः। ननु वर्णाश्रयेनास्ति प्रत्ययलक्षणम् इति निषेधस्य वर्णमात्रवृत्तिधर्मातिदेशे एव प्रवृत्त्या प्रकृते प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन सुप्तादिदेशसम्भवे आनुमानिकस्थान्यादेशभावपर्यन्तानुधावनं व्यर्थम् इति चेत् उच्यते। प्रत्ययलक्षणेनापि न प्रत्ययवृत्तिधर्मलाभः न च प्रत्ययलोपे प्रत्ययवत् इत्येव सिद्धे प्रत्ययलक्षणम् इति लक्षणपदोपादानेन तल्लाभः नाम प्रत्ययवृत्तिधर्मलाभः इति वाच्यं। लक्षणपदोपादानेन प्रत्ययनिमित्तककार्यस्य तन्निमित्तकव्यवहारस्य वा अतिदेशलाभात्। एवं आनुमानिकस्थानिवद्भावेन दीर्घाणि अहानि यस्मिन् सः दीर्घाः तस्य सम्बुद्धौ हल्ङ्यादिना सुलोपे राम इत्यादाविव उक्तरीत्या सुबन्तत्वातिदेशे असुपि इति निषेधेन रोसुपि इति न रेफः अहन् इति ऋत्वमेव। अतएव दीर्घाहो निदाघः इत्यत्र हसि च इति उत्वं सिद्ध्यति। वस्तुतस्तु हल्ङ्याभिच्यत्र सूतिसि इति समुदायस्य लोपविधानेन लोपस्थानितायाः सुत्वाद्यवच्छिन्नत्वेन अल्त्वव्याप्यधर्मावच्छिन्नत्वाभावात् अनल्विधाविति निषेधो न प्रवर्तते इति श्रौतस्थानिवद्भावेनापि दीर्घाहो निधाग इत्यत्र अतिप्रसंगो वारयितुं शक्यते इति ग्रन्थकर्तुः आशयः। भोसु भगोसु अघोसिति शान्ताः निपाताः तेषां रोर्यत्वे कृते अथवा तेषां रोर्यत्वम् इत्यर्थः। भोसित्यादित्रयाणां चादिषु अंतर्भावं कृत्वा निपातत्वम् अभिधाय विभाषा भवद्भगवतो अघवताम् इति वार्तिकं प्रत्याचक्षाणस्य वृत्तिकृतः अभिप्रायोऽयम्। परे तु तेषामपि रोर्यत्वम् इति अपि न विभाषा भवद्भगवदघवतामोच्चावस्य इति वार्तिकनिष्पन्नसंग्रहः। येषाम् अन्त्यस्य रुः स्यात् इति अवश्य च एकारः सम्बुद्धाविति तदर्थः। येषाम् अन्त्यस्य
रुः स्यात् अवश्य चैकारः संबुद्धौ इति तदर्थः। अवग्रहण सामर्थ्यात् अलोञ्चस्य इति न प्रवर्तते इति बोध्यम्। वार्तिक निष्पन्नानां त्रयाणां भोः शब्द निपातस्य च आवश्यकत्वम् अस्त्येव। इदानीं लघु प्रयत्नतर यकार विधिः उच्यते। व्योर्लघु प्रयत्नतरः शाकटायनश्च इति सूत्रम्। व्योः लघु प्रयत्नतरः शाकटायनश्च इति पदच्छेदः पदस्य इत्यधिकृतं। तच्च वकार यकाराभ्यां विशेष्यते। तथा च येन विधिस्तदन्तस्य इति तदन्तविधिः। वान्तस्य यान्तस्य च पदस्य इत्यर्थः। अतिशयेन लघुः लघुतरः। लघुतरः प्रयत्नः यस्य उच्चारणे सः लघुप्रयत्नतरः। अत्र लघुतरः प्रयत्नः यस्य इति बहुव्रीहिसमासे लघुतरप्रयत्नः इति स्यात्, परन्तु सूत्रे लघुप्रयत्नतरः इति वर्तते। तदेवं समर्थयति। अन्यपदार्थसम्बन्धोत्तरं वर्तिपदार्थप्रकर्षविवक्षया साधुः। तत्र लघुः प्रयत्नः यस्य सः लघुप्रयत्नः इत्यनेन अन्यपदार्थसम्बन्धः ज्ञातः। तदनन्तरं वर्तिपदार्थप्रकर्षविवक्षया तत्र तरप्रत्यये लघुप्रयत्नतरः इति भवति। यथा श्रुतौ लघुतरः प्रयत्नः यस्य इत्युक्तौ तु लघुतरप्रयत्नः इति बहुव्रीहिः स्यात्, परन्तु अत्र लघुप्रयत्नतरः इति वर्तते। अतः तदेवं समर्थयति। अन्यपदार्थसम्बन्धोत्तरं वर्तिपदार्थस्य प्रकर्षविवक्षया लघुप्रयत्नतरः इति प्रयोगः साधुः इति। असि इत्यनुवर्तते पूर्वसूत्रात्। शाकटायनग्रहणात् अत्र विकल्पः विधिः। यद्यपि वर्णसमाम्नाये यस्य प्राथम्यात् युवोरित्युचितं, तथापि लोपो व्योः इति लोपवारणाय सौत्रत्वम् आश्रयणीयं स्यात् इत्यतः व्योरित्युक्तं। तत्र व्योर्लघुप्रयत्नतरः इत्यत्र निर्देशे वर्णसमाम्नाये हयवरट् इत्यत्र यकारोत्तरं वकारः पठितः। तद्रीत्या अत्र युवोः इति निर्देशः कर्तव्यः वर्तते। तथा क्रियते चेत् लोपो व्योर्वलि इत्यनेन यकारस्य लोपः आपद्येतः। यकारस्य लोपः आपद्येत। तदानीं लोपवारणाय सौत्रत्वम् आश्रयणीयं स्यात्। अतः एतत् सर्वं गौरवम् इति कृत्वा व्योः इति तत्र निर्दिष्टः। प्रयत्ने लघुतरत्वञ्च येषां शैथिल्यजनकत्वं। प्रयत्ने लघुतरत्वञ्च येषां शैथिल्यजनकत्वमेव। एवञ्च वान्तस्य यान्तस्य च पदस्य लघुप्रयत्नतरः वा स्यात् इति सूत्रार्थः। अलोञ्चस्य इति अञ्चस्य भवति। आन्तर्यात् यस्य यः वस्य वः स्यात्। पदान्तयोः वकार यकारयोरिति मूलं फलितार्थकथनं। लघूच्चारणौ लघुतरोच्चारणौ इत्यर्थः। लघुप्रयत्नतरः इति सौत्रत्वात् एकवचनम्। अत्र उदाहरणं भो यच्युता। भोस् अच्युता इति स्थिते ससशोरुः इति सस्य ऋत्वे तस्य अनेन सूत्रेण यत्वे भो यच्युता। तत्र ऋत्वस्य भो भगो अघो अपूर्वस्य योसि इत्यनेन यत्वं भवति। तच्च अत्र व्योर्लघुप्रयत्नतरस्याकटायनस्य इत्यनेन लघुप्रयत्नतरः भवति यकारः। अतः भो यच्युता इति रूपं भवति। एवमेव
असावादित्यः इति अपि। अनन्तरं पूर्वसवर्णविधायकसूत्रं तन्निषेधसूत्रं च उच्यते। तत्र आदौ प्रथमयोः पूर्वसवर्णः इति पूर्वसवर्णदीर्घविधायकं सूत्रम्। अत्र अकस्सवर्णे दीर्घः इत्यतः अकः दीर्घः इति च अनुवर्तते। इको एणचि इत्यतः अचि इत्यनुवर्तते। एकः पूर्वपरयोः इत्यधिक्रियते। एवञ्च अकः प्रथमा द्वितीययोः अचिपरे पूर्वसवर्णदीर्घः एकादेशः स्यात् इति सूत्रार्थः। उदाहरणं शिवस्य अर्च्यः इति स्थिते ससजुषोरुः इति सस्य ऋत्वे तस्य अतोरोरप्लुतादप्लुते इत्यनेन उत्वे शिव उ अर्चः इत्यवस्थायाम् अत्र उत्वस्य स्थानिवद्भावेन प्रथमात्वात् अनेन प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्णदीर्घः प्रसक्तः। सः अनन्तरं नादिचि इत्यनेन वार्यते। नादिचि अत्र न आत् इचि इति पदच्छेदः अवर्णात् इचि परे न पूर्वसवर्णदीर्घः इति सूत्रार्थः। एवञ्च पूर्वोक्त उदाहरणे शिव उ अर्च्या इत्यवस्थायाम् उकारस्य स्थानिवद्भावेन प्रथमात्वात् पूर्वसवर्णदीर्घे प्राप्ते नादिचि इति अनेन सूत्रेण पूर्वसवर्णदीर्घः निषिध्यते। व्याख्यानात् प्रथमयोः इत्यनेन प्रथमा द्वितीया रूप सुबुविभक्त्योरेव ग्रहणम्। नाम तत्र प्रथमयोः इत्यत्र प्रथमशब्दः तत्र सुबादिविभक्तिषु वर्तते, एवं तिङादिविभक्तिष्वपि वर्तते। परं तत्र प्रथमयोः इति प्रथमाद्वितीया रूप सुविभक्तयोरेव ग्रहणं न तु तिङ्विभक्त्योः। पूर्वग्रहणेन अग्नि इत्यत्र पक्षे परसवर्णो मा भूत् इति सूत्रे प्रथमयोः पूर्वसवर्णः इत्यत्र प्रथमयोः सवर्णः इत्येव सिद्धे पूर्वग्रहणं किमर्थम् इति चेत् पक्षे परसवर्णोऽपि स्यात् कदाचित्, अतः परसवर्णो मा भूत् इत्यर्थं पूर्वग्रहणं। सवर्णग्रहणं तु स्पष्टार्थं। पूर्वस्य अदीर्घत्वात् पूर्वजातीय इत्यर्थे इष्टसिद्धेः इति भाष्ये स्पष्टं। पूर्वः इत्यनेन पूर्वजातीयः इत्यर्थो लभ्यते, अतः तत्र सवर्णग्रहणं केवलं स्पष्टार्थमेव। शिव उ अर्चः इत्यवस्थायाम् आद्गुणः इति गुणे शिवो अर्चः इति जाते पूर्वरूपे शिवोर्चः इति रूपं भवति। नन्वत्र आद्गुणं बाधित्वा पूर्वसवर्णदीर्घे प्राप्ते तस्य नादिचि इत्यनेन निषेधे भ्रष्टावसरन्यायेन यस्य अवसरो भ्रष्टः स भ्रष्ट एवेति पुनः आद्गुणः न स्यात् इति चेत् न तौ सतु इति वृद्धिनिर्देशेन भ्रष्टावसरन्यायस्य अत्र शास्त्रे अनाश्रयणात् इति भावः। देवदत्त हन्तृहतन्याय प्रसक्तिः किञ्च देवदत्त हन्तृहतन्यायस्य तु नात्र प्रवृत्तिः। देवदत्त हन्तृहरणे हि न देवदत्तस्य उज्जीवनं, देवदत्त हरणप्रयुक्त हरणे तु अस्त्येव देवदत्तस्य उज्जीवनं। प्रकृते तु हरणस्थानीया वृद्धिः हन्तुः पूर्वसवर्णदीर्घस्य लक्ष्ये न प्रवृत्तिः, किन्तु हननोद्यमजातीयं प्रसक्तिमात्रं प्रसक्तस्य निषेधे बाध्योज्जीवने न बाधकम्। एवं शिव उ अर्चः इत्यत्र गुणविषयेपि स्पष्टं चेदं स्वादिषु इति सूत्रे कय्यटे। एवञ्च अस्मिन् पाठे
ससशिशोरुः इत्यनेन सकारस्य ऋत्वं विहितं रौजसमौट् इति न्यासस्य अयुक्तत्वं प्रतिपादितम् अनन्तरम् अतोरोरप्लुतादप्लुते इत्यनेन रोहयत्वं विहितं तदनन्तरं हसिचा इत्यनेन रोहयत्वं विहितं अनन्तरं भो भगो अघो अपूर्वस्य योसि इत्यनेन ऋत्वस्य यत्वं विहितं यत्वस्य व्योर्लघुप्रयत्नतरस्यागटायनस्य इत्यनेन लघुप्रयत्नतरः यकारः विहितः अन्ते प्रथमयोः पूर्वसवर्णः इति पूर्वसवर्णदीर्घः नादिचि इति तन्निषेधश्च प्रतिपादितः एवं रीत्या अस्मिन् पाठे ऋत्वा उत्वा यत्वादि विधयः पाठिताः इति शुभम्।